विप्रतममाहुराहुर्विप्रतमम् कवीनाम् कवीनाम् विप्रतममाहुराहुर्विप्रतमम् कवीनाम् विप्रतमम् कवीनाम् कवीनाम् विप्रतमम् विप्रतमम् कवीनाम् विप्रतममिति विप्रतमम् कवीनामिति कवीनाम् नरुतरुतेन नरुते त्वत्पधृतेन नरुते त्वत् ऋते त्वत्पधृतरुते त्वत्क्रियते क्रियते त्वधृतरुते त्वत्क्रियते त्वत्क्रियते क्रियते त्वत्क्रियते किं किं क्रियते त्वत्क्रियते किम् क्रियते किं किं क्रियते क्रियते किं छन छन किं क्रियते क्रियते किं छना किं छन छन किं किं छनार आरे छन किं किं छनारे छनार आरे छन छनारे महा महामारे छन छनारे महा आरे महा महामार आरे महामर्कमर्कं महामार आरे महामर्कम् महामर्कमर्कं महामर्कं मघवन् मघवन् नर्कं महामर्कं मघवन् अर्कं मघवन् मघवन् नर्कमर्कं मघवन् चित्रं चित्रं मघवन् नर्कमर्कं मघवन् चित्रम् मघवन् चित्रं चित्रं मघवन् मघवन् चित्रमर्चार्च चित्रं मघवन् मघवन् चित्रमर्चा मघवन्निति मघवन् चित्रमर्चार्च चित्रं चित्रमर्चा अर्चेत्यर्चा